Om. वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै ओम शांति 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 हरि ओम श्री गुरुभ्यो नमः हरि ओम. So today we are going to start chapter 16, right? Mami, you will start repeating. Ninga mola repeat pannugo. ओम श्री परमात्मने नमः. अथ षोडशोऽध्यायः. श्री भगवानुवाच. அதுவரையும் சொல்லுங்க. அன்மியூட் பண்ணிக்கோங்க மாமி. அன்மியூட் பண்ணிக்கோங்க. இல்ல நீங்க I cannot hear you. நீங்க பேசுறது கேட்கல. அன்மியூட் பண்ணிக்கோங்க. Oh, சரி. போல. ஓகே. சொல்லு. ஓம் ஸ்ரீ பரமாத்மனே நமः. षोडशोऽध्यायः. दैव ஸ்ரீ भगवानुवाच. நான் சொல்லச்சு ரிப்பீட் பண்ணுங்க. ஆமா. சத்வ சம்சுத்தி. கட்டாய் வருது. அபயம் சத்வ சம்சுத்திஹி. அபயம் சத்வ சம்சுத்திஹி. ஞான யோக வியவஸ்திதிஹி. ஞான யோக வியவஸ்திதிஹி. ஞான யோக வியவஸ்திதிஹி. தானம் தமश्च யஜ்ஞश्च. दानं दमश्च यज्ञश्च. दानं दमश्च यज्ञश्च. स्वाध्यायस्तप आर्जवम्. स्वाध्यायस्तप आर्जवम्. स्वाध्यायस्तप आर्जवम्. अभयं सत्त्व संशुद्धिः ज्ञानयोग व्यवस्थितिः. अभयं सत्त्व संशुद्धिः ज्ञानयोग व्यवस्थितिः. अभयं सत्त्व संशुद्धिः ज्ञानयोग व्यवस्थितिः. दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्. दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्. दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्. நீங்க இப்ப மியூட் பண்ணிக்கோங்க வெங்கட்ராமன் ஜி. अहिंसा सत्यमक्रोधः. अहिंसा सत्यमक्रोधः. अहिंसा सत्यमक्रोधः.
ahimsa satyamakrodha त्यागः शान्तिरपैशुनम् त्यागः शान्तिरपैशुनम् त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम् दया भूतेष्वलोलुप्त्वम् दया भूतेष्वलोलुप्त्वम् मार्दवं ह्रीरचापलम् मार्दवं ह्रीरचापलम् मार्दवं ह्रीरचापलम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् अहिंसा सत्यमक्रोधः त्यागशान्तिरपैशुनम् अहिंसा सत्यमक्रोधः त्यागशान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम् मार्दवं ह्रीरचापलम् दया भूतेष्वलोलुप्त्वम् मार्दं ह्रीरचापलम् मार्दवं मूर्खचोल्लु मार्दवं ह्रीरचापलम् दया भूतेष्वलोलुप्त्वम् मार्दवं ह्रीरचापलम् गुड नेक्स्ट कृष्णा जी तेज क्षमा धृति शौचम तेज क्षमा धृति शोचम तेजः क्षमा धृति शोचम अद्रोहो नातिमानिता अद्रोहो नातिमानिता अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् भवन्ति सम्पदं दैवीम् sorry भवन्ति सम्पदं दैवीम् भवन्ति सम्पदं दैवीम् अभिजातस्य भारत अभिजातस्य भारत अभिजातस्य भारत तेज क्षमा धृति शौचम अद्रोहो नातिमानिता तेज क्षमा धृति शोचम अद्रोहो नातिमानिता तेज क्षमा धृति शोचम अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत भवन्ति सम्पदं दैवीम् अभिजातस्य भारत भवन्ति सम्पदं दैवीम् अभिजातस्य भारत गुड नेक्स्ट एनर्जी दम्भो दर्पोऽभिमानश्च सम्भोतार्भोऽभिमानश्च सम्भोतार्भोऽभिमानश्च क्रोधः पारुष्यमेव च क्रोधः पारुष्यमेव च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य अज्ञानं चाभिजातस्य अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् पातसं सम्पदां पातसं पारमासुरीं sorry पार्थ सम्पदमासुरीम् पार्थसं पार्थसं पारमासुरीं दम्भो दर्पोऽभिमानश्च क्रोधः
क्रोधः पारुष्यमेव च दम्भोदर्पोऽभिमानश्च क्रोधः पारुष्यमेव च दम्भोदर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् अज्ञानं चापि चातस्य पार्थ सम्पारमासुरीम् अज्ञानं चापि चातस्य पार्थ सम्पारमासुरीम् Next, Asha ji. It is chapter number 16, sloka number 5. Okay. Daivi sampadvimokshaya दैवी सम्पद्विमोक्षाय दैवी सम्पद्विमोक्षाय निबन्धाया सुरीमता निबन्धायासुरीमता निबन्धायासुरीमता माशु च सम्पदं दैवीम् माशु च सम्पदं दैवीम् माशु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव अभिजातोऽसि पाण्डव अभिजातोऽसि पाण्डव दैवी सम्पद्विमोक्षाय निबन्धाया सुरीमता दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता Read it again. दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता माशु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव माशु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव माशु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव Good. Next, Vanamala ji. द्वौ भूतसर्गौ लोकेऽस्मिन् द्वौ भूतः सर्गौ लोके द्वौ भूतः सर्गौ लोके द्वौ भूतसर्गौ लोकेऽस्मिन् अङ्गदान् अस्मिन् वरैक्कुम द्वौ भूतसर्गौ द्वौ भूतसर्गौ लोकेऽस्मिन् द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैव आसुर एव च दैव आसुर एव च दैवो विस्तरशः प्रोक्तः दैवो विस्तरशः प्रोक्तः दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु आसुरं पार्थ मे शृणु आसुरं पार्थ मे शृणु द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च ಇನ್ನೊಂದು ವಾಟಿ ಪಡಿಗೋ द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु दैवो विस्तरशः
प्रोक्तः आसुरं पार्थ मे शृणु। Good. Next, Mami. प्रवृत्तिं च निवृत्तिं च प्रवृत्तिं च निवृत्तिं च प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः जनान विदुरासुरागा जनान विदुरासुरागा न शौचं नापि चाचारः न शौचं नापि चाचारः न शौचं नापि चाचारः न सत्यं तेषु विद्यते न सत्यं तेषु विद्यते न सत्यं तेषु विद्यते प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः प्रवृत्तिं च निवृत्तिं च जनान विदुरासुरागा प्रवृत्तिं च निवृत्तिं च जनान विदुरासुरागा न शौचं नापि चाचारः न सत्यं तेषु विद्यते न शौचं नापि चाचारः न सत्यं तेषु विद्यते न शौचं नापि चाचारः न सत्यं तेषु विद्यते वेंकटरामन्जी असत्यमप्रतिष्ठं ते असत्यमप्रतिष्ठं ते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् जगताहुरनीश्वरम् जगताहुरनीश्वरम् अपरस्परसम्भूतम् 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 किमन्यत् कामहैतुकम् किमन्यत् कामहैतुकम् किमन्यत् कामहैतुकम् असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् असत्यमप्रतिष्ठं ते जगताहुरनीश्वरम् असत्यमप्रतिष्ठं ते जगताहुरनीश्वरम् अपरस्परसम्भूतम् किमन्यत् कामहैतुकम् अपरस्परसम्भूतम् किमन्यत् कामहैतुकम् अपरस्परसम्भूतम् किमन्यत् कामहैतुकम् नेक्स्ट कृष्णा जी एतां दृष्टिमवष्टभ्यः एतां दृष्टिमवष्टभ्य एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः नष्टात्मानोऽल्पबुद्धयः ஆத்மானோதான் என்னோடதுல இருக்கு ஆத்மானோ இல்லையே आत्मानोதான் நஷ்டாத்மானோதான் இருக்கு नष्टात्मानो. What is it there in others books? नष्टात्मानो மாவா Or is there a नष्टात्मानोल्प नष्टात्मानो नष्टात्मानो பச்சாய் नष्टात्मानोल्पबुद्धयः Yeah, that is what is there. Okay. I'll repeat it again. एतां दृष्टिमवष्टभ्यः एतां दृष्टिमवष्टभ्यः एतां दृष्टिमवष्टभ्यः
नष्टात्मानोऽल्पबुद्धयः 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 प्रभवन्त्युग्रकर्माणः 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 क्षयाय जगतो हिताः क्षयाय जगतो हिताः क्षयायो जगतो हिताः क्षयाय जगतो हिताः क्षयाय जगतो हिताः क्षयाय जगतो हिताः एतां दृष्टिमवष्टभ्यः नष्टात्मानोऽल्पबुद्धयः एतां दृष्टिमवष्टभ्यः नष्टात्मानोऽल्पबुद्धयः एतां दृष्टिमवष्टभ्यः नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः गुड नेक्स्ट रनर जी काममाश्रित्य दुष्पूरम् Oh, sorry. एतां दृष्टि अवष्टभ्य. There is no visargam there. एतां दृष्टि एकां दृष्टि There is no अवष्टभ्यः. Now अवष्टभ्य only. there is a visarga No visargam. but there is a visarga in this book. I'll just refer my Gorakhpur text and tell you after this. अवष्टभ्य. Just एतां दृष्टि a अवष्टभ्य. minute, I'll just get the book. Chapter 16. Because I refer to that Gorakhpur's shloka number Sloka number 9. 16. 9. 9. Number 9. Oh, 9. Sorry, 9. Ekam drishtimavashtabhya. Yeah, there is no visarga. How many of you have visarga in your book? No, nobody is. I don't have. No I don't- visargam. No visarga. No visarga. Okay. Then we will cancel that visarga because there is a visarga in this book, but the original text doesn't have a visarga. இல்ல இல்ல நம்ம சொல்லும் போதே போட்டுட்டேன். No, there is no visarga means we will not say. Okay. Yes. It- Etam drishtimavashtabhya only. Okay. You can repeat it once, Krishna ji, the whole sloka. Please repeat it once. एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः Good. Next, Ranet ji. Kamamashritya dushpuram. काममाश्रित्य तुष्पूरम् Dambhamanamadaanvitaah. Dambhamana, it is not na. Dambhamana. Madanvitaah. Good.
दम्भमान् नामधान्विताः Pitaha. पिताः Yes. Mohat grihitva sadgrahan. मोहात् गृहीत्वा सता Grihitva. Grihitva. गृहीत्वा Grihitva. गृहीत्वा सत्ग्राहान् Repeat. मोहात् गृहीत्वा सत्ग्राहान् No, wait. You repeat it. Mohat मोहात् grihitva गृहीत्वा sadgrahan. सत्ग्राहान् Mohat grihitva sadgrahan. मोहात् गृहीत्वा सत्ग्राहान् Good. मोहात् गृहीत्वा सत्ग्राहान् प्रवर्तन्ते शुचिव्रताः प्रवर्तन्ते शुचिव्रताः प्रवर्तन्ते शुचिव्रताः Good. काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः मोहात् गृहीत्वा सत्ग्राहान् प्रवर्तन्ते शुचिव्रताः मोहात् गृहीत्वा सत्ग्राहान् प्रवर्तन्ते शुचिव्रताः. Good. Next, Asha ji, are you there? Asha ji? Yeah. चिन्तामपरिमेयां च चिन्तामपरिमेयां च Hello? Asha ji, you're चिन्तामपरिमेयां च. okay. Pralayantamupash. Hello, are you able to hear me? Can you hear me? प्रलयान्तामुपाश्रिताः प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः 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 एतावदिति निश्चिताः एतावदिति निश्चिताः एतावदिति निश्चिताः चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिताः चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिताः चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः एतावदिति निश्चिताः कामोपभोगपरमाः एतावदिति निश्चिताः कामोपभोगपरमाः एतावदिति निश्चिताः. Good. Vanamala ji. आशापाशशतैर्बद्धाः आशापाशशतैर्बद्धाः आशापाशशतैर्बद्धाः
बद्धाः कामक्रोधपरायणाः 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 ईहन्ते ईहन्ते कामभोगार्थम् ईहन्ते कामभोगार्थम् ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् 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 आशापाशशतैर्बद्धाः कामक्रोधपरायणाः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयन् ईहन् सञ्चयान् ओके ओके ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान्. Goodness, we have done 12 slokas from this chapter. I think IRG you have just entered. We have done from the 16th chapter first 12 slokas. We'll do the revision again, starting from Mami once again. Each one of you will chant the first sloka. Okay, Mami, you start. Mami, unmute பண்ணிக்கோங்க மாமி. நீங்க பேசுறது கேட்கல. இல்ல ஒரு ஸ்லோகம் தானே. ஒரு ஸ்லோகம் தான். Each one of you read the श्री भगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्. Next, Venkataramanji. श्री भगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः Mami, நீங்க மியூட் போட்டுக்கோங்க மாமி ப்ளீஸ். दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्. गुड कृष्णा जी. श्री भगवानुवाच अभयं सत्त्व संशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्. गुड रेनेट जी. श्री भगवान् उवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः स्थितिः Yes, you are right. दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्. Swadhyaya. Can you read it again? Swadhyas. Again? Yes. Abhayam sattvasamshuddhihi yoga vyavastitihi danam damascha yajnascha swadhyaya stapa archavam. Good. Next, IRG. ओम श्री भगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्. Next, Asha ji.
Unmute yourself, ma. Unmute. श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् Good. Vanamala ji. श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् Good. Mami, ரெண்டாவது ஸ்லோகம். Unmute பண்ணிக்கோங்க. अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वं माधवं क्रीरचापलम् Good. Venkataraman ji. अहिंसा सत्यमक्रोधः त्यागशान्तिरपैशुनम् दया भूतेष्वलो लुप्त्वं मार्दवं क्षीररसाफलम्. Okay, next Krishna ji. अहिंसा सत्यमक्रोधः त्यागः शान्तिरपि You won't say the visarg fully. Tyaga shantirapayshunam. अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलम् Next energy. अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलम्. Good. Iyer ji. अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्तं मार्दवं ह्रीरचापलम्. Next Asha ji. अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलम् Good. Vanamala ji. अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलम्. Mami. तेजक्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत. Good. Next Venkataraman ji. तेजक्षमा धृतिः शौचम् अद्रोहो नादिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत. Krishna ji. तेज क्षमा धृति शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत Good. Next energy. तेज क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं देवीम् अभिजातस्य भारत. Good. Iyer ji. तेजक्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत. Good. Next Asha ji. तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता
भवन्ति सम्पदं दैवीम् अभिजातस्य भारत. Good. Vanamalaji. तेजश्क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत. Namaskaram Sudhaji, you have now entered. We are doing chapter number 16. We have finished first 12 slokas. We are going to the revision. Can you read sloka number 3? Namaste, Ji. I'm so sorry, I went out, came back just now, and the thing is, I'm not getting pages. Okay, now you follow Mami. Now she'll be reading the 4th sloka of chapter 16, right? Chapter 16. Mami, neenga 4th sloka padinga, Mami. दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थः सम्पदमासुरीम्. Venkataramanji. दम्भो दर्पोऽभिमानश्च क्रोधमपारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम्. Good, Krishna ji. दम्भो दर्पोऽभिमानश्च क्रोधपारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम्. Good, Rene ji. हम्भो दर्पोऽभिमानश्च क्रोधः Ayyaji, you potukonga. पारुष्यमेव च अज्ञानं च विजातस्य पार्थ सम्पदमासुरीम्. Do it. Yeah, just a minute. Ayyaji, neenga mute pannikonga. You are also reading along with Rene ji. Yeah. Yeah, Rene ji, can you read it again? Okay, doke. Dhambo darpoభిమానశ్చ क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम्. Good. Ayyaji, now you can read. Sorry about that. That's Okay. okay. That's okay. दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम्. Next, Asha ji. दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम्. Vanamala ji. दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थः सम्पदमासुरीम्. Good. Sudha ji, can you? 4th. दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम्. Good. Mami, next. Sloka number 5. दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मासु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव. Good. Mute pannikonga. Mama. Venkataraman. दैवी सम्पत् विमोक्षाय निबन्धायासुरीमता आसुरीमता मा सुचपसम्पदं दैवीम् अभिजातोऽसि पाण्डव. Next, Krishna ji. देवी सम्पत् विमोक्षाय Venkataraman ji, can you read? निबन्धायासुरीमता
मासु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव. Good. Krishna ji. देवी सम्पद्विमोक्षाय निबन्धाय सुरीमता मा शुच सम्पदं दैवीम् अभिजातोऽसि पाण्डव. Next, Renet ji. दैवी सम्पादिमोक्षाय निबन्धाय सुरीमता मा शोचः सम्पदं Mahashuchah. Mahashuchah. मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव. Good. Next, Harir ji. Thank you. दैवी सम्पद्विमोक्षाय निबन्धाय सुरीमता निबन्धाय सुरीमता. निबन्धाय सुरीमता दैवी सम्पद्विमोक्षाय निबन्धाय सुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव. Next, Asha ji. दैवी सम्पद्विमोक्षाय निबन्धाय सुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव. Good. Vanmala ji. दैवी सम्पद्विमोक्षाय निबन्धाय सुरीमता मासु च सम्पदं दैवी अभिजातोऽसि पाण्डव. Good. Next, Sudha ji. दैवी सम्पद्विमोक्षाय निबन्धाय सुरीमता मा शुच सम्पदं दैवीम् अभिजातोऽसि पाण्डव. Good. Mami. Next. Mami, unmute பண்ணிக்கோங்க. प्रवृत्तिं च निवृत्तिं च. ஆறாவது ஸ்லோகம். द्वौ भूतसर्गौ लोकेऽस्मिन् दैवासुर एव च. दैव आसुर एव च. दैव आसुर एव च. दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु. Good. Venkataraman ji. द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च. दैवो विस्तरश्च प्रोक्तः आसुरं पार्थ मे शृणु. Good. Krishna ji. द्वौ भूतसर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु. Good. Renet ji. द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु. Good. Mayur ji. द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु. Good. Next, Asha ji. द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु. Good. Next, Vanmala ji. द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु. Good. Sudha ji.
द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दश प्रोक्तः आसुरं पार्थ मे शृणु. प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते न शौचं नापि चाचारः न सत्यं तेषु विद्यते. प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते. Good. Next, Krishna ji. प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते. Good. Energy. प्रवृत्तिं च निवृत्तिं च ज्ञानाना विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते. Good. Iyer ji. प्रवृत्तिं च निवृत्तिं च जनाना विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते. Asha ji. प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः जनान विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते. Good. Next, Vanamala ji. प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते. Good. Sudha ji. प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते. Good. Mami, next. Mami, unmute பண்ணிக்கோங்க. असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्त्यकामहैतुकम्. Next, Venkataraman ji. Sir, நீங்க unmute பண்ணிக்கோங்க. Venkataraman ji, I can't hear you. असत्यमप्रविष्टं ते जगताहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम्. Next, Krishna ji. असत्यं प्रतिष्ठं ते असत्यमप्रतिष्ठं ते. असत्यं प्रतिष्ठं ते Ma, you have to pronounce it fully. Asatyamapratishtham te. असत्यमप्रतिष्ठं ते Yes. जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम्. Next, energy. असत्यामप्रतिष्ठं ते जगताहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम्. Good. Next, Iyer ji. असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम्. Asha ji. असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम्
अपरस्परसम्भूतं किमन्यत् कामहैतुकम्. Good. Vanmala ji. असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम्. Good. Sudha ji. असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम्. Good. Next, Mami. 9th. एतां दृष्टिमवष्टभ्य नष्टात्ममोल्पबुद्धयः प्रभवत्युग्रकर्माणः क्षयाय जगतो हिताः. Venkataraman ji. एतां दृष्टिमवष्टभ्य नष्टात्मनो अल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः. Good. Next, Krishna ji. एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः. Good. Rene ji. एथं दृष्टिमवष्टभ्य नष्टात्मानोपबुद्धया प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः. Mami, நீங்க மியூட் பண்ணிக்கோங்க. ஐயர் ஜி. एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः. Good. Asha ji. एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः. Good. Vanmala ji. एतां दुष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः. Good. Next, Sudha ji. एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः. Good. Mami. 10th. काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिस्मृताः. Venkataraman ji. काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः. Good. Krishna ji. काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्राहान् मोहात् गृहीत्वा सद्ग्राहान् मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः. Next, Rene ji. कामामाश्रित्य दुष्पूरं दम्भमानमदान्विताः
मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तं ते शुचिव्रताः Next, Ayerji. कामामाश्रित्य दुष्पूर Renetji. Oh, sorry. Thank you. Sorry. Yeah. कामामाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः. Good. Ashaji. काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः. Good. Vanamalaji. काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः Good. Sudhaji. काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः. I'll read the next 11th and 12th. You please follow. And we will do the revision in the next class. Chintam parimeyam cha pralabdhanopashritaha kamopabhoga paramaha etavati nishchitaha आशापाशशक्तिं बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसंशयान्. Okay, that's okay. I say the concluding prayers. Om Purnamada पूर्णमिदं पूर्णात् पूर्णमुदच्य पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्ति शान्ति शान्ति. हरि ओम श्री गुरुभ्यो नमः. हरि ओम. सर्वेभ्यः नमस्कारः. राम राम. नमस्कार मैम. नमस्कारः. Thank you. धन्यवादः नमस्कारः. धन्यवादः എല്ലാവർക്കും. Mahaji, महत् Yes. why is it I'm not getting the messages? I don't know. You are there in the group. You are there in Ask Panchajanya 3. A new, not old group, this is no, new no. group. Ask Panchajanya 3 has been found by Narayananji, where he has included all the names from the Panchajanya 2 Yes. group. Initially I had a problem and then he rectified it, but now I'm not getting the messages. Oh, I shall tell Narayananji to include you because he is admin. Okay. Yeah, thank you. Because last week, last Saturday, I didn't know that there was no class. Oh, I didn't get that message. yeah. I had given a message here. Right. Okay, I shall tell Narayananji, right? Dhanyawad. Mahalakshmi, one more question. Yes. See, actually, last week also we didn't have a class because you had to go somewhere. Yes. Before that, actually, you had done up to 10th sloka of chapter 15, right? And then I think you had sent a recording also for the remaining ones. So I was thinking it would be good if we can go through that from 11th through the 20th. Okay, we can do it. Next class we shall do it. Oh, yes. Thank you. And again, I can do it. Nobody. Great. Next class we will do first that 12 slokas of the 15th chapter. Huh. Then we will go to the 16th chapter. Okay. Thank you. Done. Dhanyawad. Namaste. ಧನ್ಯವಾದः ಎಲ್ಲರಿಗೂ. Namaskar. Thank you ma'am. नमस्कारः. Thank you. Thank you. धन्यवादः महालक्ष्मी.